దక్షిణ భారతాన కర్ణాటక రాష్ట్రంలో చిక్కబలాపూర్ నగర సమీపంలో యుగ యుగాలుగా వెలిసి అలరారుతున్న పాపాగ్ని క్షేత్రమహత్యాన్ని వివరిస్తూ నే రాసి స్వరపరిచిన ఈ పాట మీకోసం సుజ్ఞానాజల జననం పొందిన ఉద్గమ ఉద్గమస్థానం పాపా పంచాక్షరియే పంచనదులుగా పుట్టిన భూమి సుజ్ఞానాజల జననం పొందిన ఉద్గమ ఉద్గమస్థానం పాపా పంచాక్షరియే పంచనదులుగా పుట్టిన భూమి పాపా నమ శివాయ నమ శివాయ శివాయ నమ నమ శివాయ त्रिलोकसेवितत्रिशूलधारी त्रिकालहरुणी पापाग्नि त्रिदलपूजिता त्रिनेत्रविभुनी गङ्गाधरणि पापाग्नि त्रिलोकसेवितृशूलधारी त्रिकालहरुणी पापाग्नि त्रिदलपूजिता त्रिनेत्रविभुनी गङ्गाधरणि पापाग्नि नमः शिवाय नमः शिवाय शिवाय नमः नमः शिवाय अन्नपूर्णसः विश्वनाथुनि दक्षिणकाशी पापाग्नि पञ्चमुखुडु श्रीविश्वकर्मणि दिव्यसन्निधि पापाग्नि अन्नपूर्णसः विश्वनाथुनि दक्षिणकाशी पापाग्नि पञ्चमुखुडु दिव्य दिव्यसन्निधि पापाग्नि कालज्ञानम् रासिन ब्रह्मम् ध्यानक्षेत्रम् पापाग्नि मानवजन्म मर्मम् तेलिपिन धर्मस्थानं पापाग्नि कालज्ञानम् रासिन ब्रह्मम् ध्यानक्षेत्रम् पापाग्नि मानव जन्मा तेलिपिन तेलिपि न पापाग्नि नमः शिवाय नमः शिवाय शिवाय नमः नमः शिवाय अज्ञानान्ध तिमिरम्बापि ज्ञानज्योति पापाग्नि इह परतत्वं प्रभवित प्रचुरित पवित्रक्षेत्रं पापाग्नि अज्ञानान्धतिमिरम्बापिडि ज्ञानज्योति पापाग्नि इह परतत्त्वम् प्रभवित प्रचुरित पवित्रक्षेत्रम् पापाग्नि नमः शिवाय नमः शिवाय शिवाय नमः नमः शिवाय मुनिजनपोषित ऋषिगणपालित महिमान्वितमठ पापाग्नि जपतपध्यानं ब्रह्मज्ञानं भासितभूमि पापाग्नि मुनिजनपोषितऋषिगणपालितमहिमान्वितमठपाग्नि जपतपध्यानं ब्रह्मज्ञानं भासितभूमि पापाग्नि नमः शिवाय नमः शिवाय शिवाय नमः नमः शिवाय नमः शिवाय नमः शिवाय शिवाय नमः य शिवाय शिवाय नमः शिवाय कोपी गोपि प्रसाद नमस्ते